शिरस्तस्तु गुरुना आशसंसितः वक्षस्तस्यैव विप्राणां शेषेत्वने मो भवे विष्णुशक्ति समुत्पन्ने चित्रवर्णे महीतले अनेक रत्न संपन्ने भूमि देवी नमोस्तुते समुद्रवसने देवी पर्वतस्तनमन्नरे नाचं करिष्ये भूदेवी पादघातं समस्महे कटीकर्ण समायेत्वा पूर्वराम शिरस्तदा समुन्नत रदश्यैव सौष्ठवन्नाम दद्दये नायेन करनेकायो वामो वक्षस्थितकरः चरणक्षाभिदक्षाभि दक्षिणस्तुभनेकर कण्ठेनादम्बये गीतम् हस्तेनादं प्रदर्शये चक्षुभ्यां दक्षेद्भावं पादाभ्यां तालमाचरे यतो हस्तस्ततो दृष्टि यतो दृष्टिस्ततो मनः यतो मनस्ततो भावो यतो भावस्ततो रसः दुःखातानं समाप्तानं शोकातानं तपस्विनं विश्रान्तिजनने काले तालमेतद्विष्यति न तज्ज्ञानं न तत्शिल्पं न सा विज्ञानसत्कला न सा योगो न तत्कर्म नाट्येऽस्मिन् अनदृष्टे जग्रावाक्तिरुग्वेद सामञ्चोद्गीतमेव च यजुर्वेदा तमभिनया रसानादमदागतिः आङ्गिकं भुवनं यस्य वाचिकं सर्ववामयम् आवायं चन्द्रतारायि स्तं वन्दे सात्विकं शिवम् एतच्चतुर्विधो वेदं नटनं त्रिविधं श्रुतं नाच्यं वृत्तं नृत्यमिति मुनिभिः भरतादिभिः नाच्यं तन्नाटकं चैव पूज्यं पूर्वकदायितम् भावाभिनयहीनं तु नृत्यमित्यभिनीयते रसभावव्यञ्जनादियुक्तं नृत्य विधीयते एतत्त्रयं विधा भिन्नं लास्यताण्डवकसंज्ञतं सुकुमारं तु तल्लास्यं मुद्धतं ताण्डवं विदुः धन्यवादाः।